आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे। यो वः शिवतमो रथस्तस्य भाजयते हनः उशतीरिव मातरः। तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वत आपो जनयता जनः। हिरण्यवर्णाश्रुजयः पावकायाशु जातः कश्यपो यास्मिन्द्रः। अग्नीया गर्भम् दधिरे विरूपास्तान आपः सर्गस्यो न भवन्तो। या सागुम् राजा वरुणो जाति मध्ये सत्यानृते अपपश्यन् जनानाम्। मधुश्च्युतः सुजयो याः पावकास्तान आपः सर्गस्यो न भवन्तो। यासाम् देवादिवि गृह्णन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति। याः पृथिवीम् पयसोन्दन्ति शुक्रास्तान आपः सर्गस्यो न भवन्तो। शिवेन मा चक्षुषा पश्यता पश्यवया तनुवोपस्पृशत।